मणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकर्णिकां भूर्भुवस्व श्रीकाशी कोतवालाय स्वस्ति नः इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु बृहदस्वा मरुतः वृष्टिमातरः सुभन्यावान् विदते भुजगमयः अग्निर्जेहवाम् अनलः सूर्यचक्षसो विश्वे नो देवा अवसागमन्ते भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्ट्वागुं सत्सन्नो दिव्यसेमहि देवहितं यदायो नतमिन्नो शरदो अन्ति देवा यत्रान्यशकराज्यरसन्तनो नाम पुत्रासो यत्र पितरो भवन्ति मानो मर्यादिविकता युनन्तो आदित्यो रतिनिरन्तर्यमनितिर्माता सविता समुद्रा देवा आदिते पञ्चजना आदितिर्जातमदितिर्जानित्वं द्यौः शान्तिरन्तरिक्षं शान्ति पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्ववेदेवाः शान्तिर्ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहते ततो नो अभयं कुरु गुरुव्रजाभ्यो भयं नः पाशुभ्यः सुशान्तिर्भवतु। महागणाधिपतये नमः।